ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ वन्दे विसरस्पत्यवाजेषु वाजिनी रदा आपूषेव नः सनिम् उतस्या नः सरस्वती घोराहिरण्यवर्तनिः वृत्रघ्नीवष्टिसुष्टुतिम् यस्या अनन्तो अह्रूतस्पेषश्च रिष्णुरर्णवः अमश्चरातिरोरुवत् सा नो विश्वा अतिद्विषस्पसृरन्या ऋतावारी अतन्नहे एव सूर्याः उत नः प्रिया प्रियासु सप्तस्पसासु जुष्टा सरस्वती स्तोम्याभूत् आपपृषी पार्थिवान्युरुरजो अन्तरिक्षम् सरस्वती निदस्पातु त्रिषधस्था सप्तधातुः पञ्च जाता वर्धयन्ती वाजे वाजे हव्याभूत् प्रजामाहिम्ना महिना सुचेकीते द्युम्नेभिरन्या अपसामपस्तमा रथा इव बृहती बिभ्वने कृतोपस्तुत्या चिकितुषा सरस्वती सरस्वत्यभिनो नेषिपस्योमापस्फरीः पया सामान आधक् जुषस्तानः सख्या वेश्या च मात्वत्क्षेत्राण्यराणानि गन्म। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।